जयति तेऽधिकं कृष्णा जन्मना व्रजः श्रयत इंदिरा कृष्णा शश्वतत्र हि दृश्यतां कृष्णा दिक्षुदावगाः त्वयिर्दासवः कृष्णा त्वां विचिन्वते शरतु दाशये कृष्णा साधुजात सत्सरसि जोधरा कृष्णा श्रीमुषादृशा सुरदनादते कृष्णा सुखदासिका वरदनिघ्नतो कृष्णानेगकिंवदा विषजलाशया कृष्णा व्यालरक्षसात् वर्षमारुतात् कृष्णा वैद्युदानलात् वृषमयात्मजात् कृष्णा विश्वतो भयात् वृषभते वयं कृष्णा रक्षिता मुहुः न खलु गोपिका कृष्णानन्दनो भवान् अखिल देहिनां कृष्णा अन्तरात्मदृक् विगन सात्विको कृष्णा विश्वगुप्तये सगौदेयवान् कृष्णा शाश्वताङ्कुले विरचिता भयं कृष्णा वृष्णिधुर्यते चरणनीयुषां कृष्णा संसृतेर्भयात् करशरोरुगं कृष्णा कान्तकामदौ शिरसि देहिन कृष्णा श्रीकरद्रुगम् व्रज जनार्तिहन् कृष्णा वीरयोषितां निज जनस्मय कृष्णा ध्वंसनस्मित भजसखे भवत् कृष्णा किं करिष्मनो जनरुहाननं कृष्णा चारुदर्शय प्रणत देहिनां कृष्णा पापकर्षणं तृणचरानुगं कृष्णा श्रीनिकेतनम् पणिपणार्पितं कृष्णा ते पदाम्बुजं तुलुकुशेषु न कृष्णा तृप्तिर्यच्छयम् मधुरया गिरा कृष्णा वल्गुवाक्यया बुधमनोज्ञया कृष्णा पुष्करेक्षण इति करेमा कृष्णा वीरमुद्यते अधरसिन्धुना कृष्णा तव कथामृतं कृष्णा तप्तजीवनं कविभिरीडितं कृष्णा कल्मषापहम् श्रवणमङ्गलं कृष्णा श्रीमदानन्दं पुरिजनप्रिये कृष्णा पूरिता जना प्रहसितं प्रिये कृष्णा प्रेम वीक्षण विहरणं च ते कृष्णा ध्यानमङ्गलम् रजसि संवितो कृष्णाया हृदि वृषा पुलकनो मन कृष्णा शोभयन्ति मे छलसि यत्प्रजा कृष्णाचारयन् पशून् नलिनसुन्दरं कृष्णा नाथते पदम् शिलतृणा गुरै कृष्णा सीदनीदिना कलिलतां मन कृष्णा कान्तगच्छति दिनपरीक्षये कृष्णा नीलकुण्डलैः वनरुहाननं कृष्णा बिभ्रताव्रतम् धनरजस्वलं कृष्णा दर्शयन् मुहुः मनसि नस्वरं कृष्णा वीरयच्छसि प्रणतकामदं कृष्णा पद्मजार्चितं धरणिमण्डनं कृष्णा ध्येयमापति चरणपङ्कजं कृष्णा सन्तमञ्जते रमणनस्तने कृष्णा अर्पयाति सुरतवर्धनं कृष्णा शोकनाशनं स्वरितवेणुना कृष्णा सुष्ठुचुम्बितम् इतरराज कृष्णा स्मारणं गणा इतरवीरण कृष्णा वेदरामृतम् अटति यद्भवान् कृष्णा अह्निकाननो धृतियुगायते कृष्णा त्वामपश्यता कुटिलकुन्तलं कृष्णा श्रीमुपञ्चते जडौदीक्षता कृष्णा पश्मदृशा पतिसुतान्वय कृष्णा भ्रातृबान्धवान् अतिविलङ्घ्यते
कृष्ण अच्युतागताः गतिविधस्तवो कृष्णा गीतमोहिता हितवयोषिता कृष्णा कष्टदेनिषे रहसि संविदं कृष्णा हृच्छयोदय प्रहसिताननं कृष्णा प्रेम वीक्षणम् प्रगतलक्ष्यो कृष्णा धाम विद्यते मुकुरनिवृता कृष्णा मुच्यते मनः व्रजवनौकसां कृष्णा व्यक्तिरङ्गते व्रजुनहन्ध्यलं कृष्णा विश्वमङ्गलम् व्रजमनासनं कृष्णा त्वत्प्रभात्मना स्वजनहृद्विजा कृष्णा यज्ञशोदनम् राम राघव कृष्णा राम राघव राम राघव सीता राम राघव कृष्ण केशव राधा गोपी माधव कृष्ण केशव राधा गोपी माधव राधा गोपी माधव यत्ते सुजात चरणाम्बुरुहंस्तनेषु भीताशनैः प्रियदधीमहि कर्कशेषु तेन हाटवीम् आटसि तथ्यतथेन किं स्वित् कूर्पातिथिर्भ्रमतिथिर्भवतायुषां इति गोप्यः प्रगायन्त्यः प्रलभन्त्यश्च चित्रदा रुरुदुः सुस्वरं राजन् कृष्णदर्शन लालसा कृष्णदर्शन लालसा कृष्णदर्शन लालसा तासामाविरभूषौरिः स्मयमानमुखाम्बुजया पीताम्बरधरश्रगे साक्षान्मन्मथ मन्मथः तं विलोक्यागतं प्रेष्टं प्रीत्युत्पुल्लदृशोबलः उत्तस्तु युगपति सर्वा धन्वप्राणो वागतो